श्रीगुरुभ्यो नमः। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। துர்கா சப்தசதியில பிரதம சரித்திரத்துல முதல் அத்தியாயம். ஓம் நமச்சண்டிகாயை. ஓம் நமச்சண்டிகாயை. ஓம் I'm Markandeya உவாச்ச. ஓம் I'm Markandeya உவாச்ச. सावर्णिः सूर्यतनयः. सावर्णिः सूर्यतनयः. सावर्णिः सूर्यतनयः. यो मनुः कथ्यतेष्टमः. यो मनुः कथ्यतेष्टमः. यो मनुः कथ्यतेष्टमः. निशामय तदुत्पत्तिम्. निशामय तदुत्पत्तिम्. निशामय तदुत्पत्तिम्. विस्तरात् गदतो मम. विस्तरात् गदतो मम. विस्तरात् गदतो मम. सावर्णिः सूर्यतनयः. सावर्णिः सूर्यतनयः. सावर्णिः सूर्यतनयः. यो मनुः कथ्यतेष्टमः. यो मनुः कथ्यतेष्टमः. यो मनुः कथ्यतेष्टमः. निशामय तदुत्पत्तिम्. निशामय तदुत्पत्तिम्. निशामय तदुत्पत्तिम्. विस्तराद् गदतो मम. विस्तरात् गदतो मम. विस्तरात् गदतो मम. सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः. सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः. सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः. निशामय तदुत्पत्तिं विस्तराद् गदतो मम. निशामय तदुत्पत्तिं विस्तरात् गदतो मम. निशामय तदुत्पत्तिं विस्तरात् गदतो मम. सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः. सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः. सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः. निशामय तदुत्पत्तिं विस्तराद् गदतो मम. निशामय तदुत्पत्तिं विस्तरात् गदतो मम. निशामय तदुत्पत्तिं विस्तरात् गदतो मम. सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः. निशामय तदुत्पत्तिं विस्तराद् गदतो मम. सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः. निशामय तदुत्पत्तिं विस्तरात् गदतो मम. सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः. निशामय तदुत्पत्तिं विस्तरात् गदतो मम. महामायानुभावेन. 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 यथा मन्वन्तराधिपः. यता मन्वन्तराधिपः। यता मन्वन्तराधिपः। स बभूव महाभागः। स बभूव महाभागः। स बभूव महाभागः। सावर्णिस्तनयो रवेः। सावर्णिस्तनयो रवेः। सावर्णिस्तनयो रवेः। महामायानुभावेन। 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 यथा मन्वन्तराधिपः। यथा मन्वन्तराधिपः। यथा मन्वन्तराधिपः। स बभूव महाभागः। स बभूव महाभागः। स बभूव महाभागः। இந்த பபூவல முதல் பா அழுத்த வேண்டாம், ரெண்டாவது அழுத்தி சொல்லலாம். ச பபூவ மகாபாகः। स बभूव महाभागः। स बभूव महाभागः। सावर्णिस्तनयो रवेः। सावर्णिस्तनयो रवेः। सावर्णिस्तनयो रवेः। महामायानुभावेन यथा मन्वन्तराधिपः। महामायानुभावेन यथा मन्वन्तराधिपः। महामायानुभावेन यथा मन्वन्तराधिपः। स बभूव महाभागः सावर्णिस्तनयो रवेः। स बभूव महाभागः सावर्णिस्तनयो रवेः। स बभूव महाभागः सावर्णिस्तनयो रवेः। महामायानुभावेन यथा मन्वन्तराधिपः। महामायानुभावेन यथा मन्वन्तराधिपः। महामायानुभावेन यथा मन्वन्तराधिपः। स बभूव महाभागः सावर्णिस्तनयो रवेः। स बभूव महाभागः सावर्णिस्तनयो रवेः। स बभूव महाभागः सावर्णिस्तनयो रवेः। महामायानुभावेन यथा मन्वन्तराधिपः। स बभूव महाभागः सावर्णिस्तनयो रवेः। महामायानुभावेन यथा मन्वन्तराधिपः। स बभूव महाभागः सावर्णिस्तनयो रवेः। महामायानुभावेन यथा मन्वन्तराधिपः। बभूव महाभागः सावर्णिस्तनयो रवेः। स्वारोचिषेन्तरे पूर्वं। स्वारोचिषेन्तरे पूर्वं। स्वारोचिषेन्तरे पूर्वं। चैत्रवंश समुद्भवः। चैत्रवंश समुद्भवः। चैत्रवंश समुद्भवः। सुरथो नाम राजाभूत्। सुरदो नाम राजाभूत्। सुरदो नाम राजाभूत्। समस्ते क्षितिमण्डले। समस्ते क्षितिमण्डले। समस्ते क्षितिमण्डले। स्वारोचिषेन्तरे पूर्वं। स्वारोचिषेन्तरे पूर्वं। स्वारोचिषेन्तरे पूर्वं। चैत्रवंशसमुद्भवः। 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 सुरथो नाम राजाभूत्। सुरदो नाम राजाभूत्। सुरदो नाम राजाभूत्। समस्ते क्षितिमण्डले। समस्ते क्षितिमण्डले। समस्ते क्षितिमण्डले। स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः। स्वारोचिषेन्दरे पूर्वं चैत्रवंशसमुद्भवः। स्वारोचिषेन्दरे पूर्वं चैत्रवंशसमुद्भवः। सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले। सुरतो नाम राजाभूत् समस्ते क्षितिमण्डले। सुरतो नाम राजाभूत् समस्ते क्षितिमण्डले। स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः। स्वारोचिषेन्दरे पूर्वं चैत्रवंशसमुद्भवः। स्वारोचिषेन्दरे पूर्वं चैत्रवंशसमुद्भवः। सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले। सुरतो नाम राजाभूत् समस्ते क्षितिमण्डले। सुरतो नाम राजाभूत् समस्ते क्षितिमण्डले। स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः। सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले। स्वारोचिषेन्दरे पूर्वं चैत्रवंशसमुद्भवः। सुरतो नाम राजाभूत् समस्ते क्षितिमण्डले। स्वारोचिषेन्दरे पूर्वं चैत्रवंशसमुद्भवः। सुरतो नाम राजाभूत् समस्ते क्षितिमण्डले। तस्य पालयतः सम्यक्। तस्य पालयतः सम्यक्। तस्य पालयतः सम्यक्। प्रजाः पुत्रानिवौरसान्। प्रजाः पुत्रानिवौरसान्। प्रजाः पुत्रानिवौरसान्। बभूवुः शत्रवो भूपाः। बभूवुः शत्रवो भूपाः। बभूवुः शत्रवो भूपाः। भूपाः विसर्गं। भूपाः भूपाः। कोला विध्वंसिनस्तदा। कोला विध्वंसिनस्तदा। तदा அழுத்த வேண்டாம். तदा ओके। तदा कोला तदा ओके। कोला विध्वंसिनस्तदा। कोला विध्वंसिनस्तदा। तस्य पालयतः सम्यक्। तस्य पालयतः सम्यक्। तस्य पालयतः सम्यक्। प्रजाः पुत्रानिवौरसान्। प्रजाः पुत्रानिवौरसान्। प्रजाः पुत्रानिवौरसान्। बभूवुः शत्रवो भूपाः। बभूवुः शत्रवो भूपाः। भूपाः। बभूवुः शत्रवो भूपाः। कोला विध्वंसिनस्तदा। कोला विध्वंसिनस्तदा। कोला विध्वंसिनस्तदा। तस्य पालयतः सम्यक्। प्रजाः पुत्रानिवौरसान्। तस्य पालयतः सम्यक् प्रजाः पुत्रानिवौरसान्। तस्य पालयतः सम्यक् प्रजाः पुत्रानिवौरसान्। बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा। बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा। बभूवुः शत्रवो भूपाः कोला வித்வம்சினஸ்ததா. இந்த தாவை எழுத்த வேண்டாம், ததா கடைசி எழுத்து தா. ததா ததா. ஓகே. தஸ்ய பாலயதः सम्यक् பிரஜாः புத்ரானிவௌரசான். தஸ்ய பாலயதः सम्यक् பிரஜாः புத்ரானிவௌரசான். தஸ்ய பாலயதः सम्यक् प्रजाः पुत्रानिवौरसान्। बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा। बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तथा। बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तथा। तस्य पालयतः सम्यक् प्रजाः पुत्रानिवौरसान्। बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा। तस्य पालयतः सम्यक् प्रजाः पुत्रानिवौरसान्। बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा। तस्य पालयतः सम्यक् प्रजाः पुत्रानिवौरसान्। बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा। तस्य तैरभवद्युद्धम्। तस्य तैरभवद्युद्धम्। तस्य तैरभवद्युद्धम्। अतिप्रबलदण्डिनः। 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 न्यूनैरपि सतैर्युद्धे। न्यूनैरपि सधैर्युद्धे। न्यूनैरपि सधैर्युद्धे। कोला विध्वंसिभिर्जितः। कोला विध्वंसिभिर्जितः। कोला विध्वंसिभिर्जितः। तस्य तैरभवद्युद्धम्। तस्य तैरभवद्युद्धम्। तस्य तैरभवद्युद्धम्। अतिप्रबलदण्डिनः। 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 न्यूनैरपि सतैर्युद्धे। न्यूनैरपि சதைர்யுத்தே. அந்த இடத்துல இந்த வாக்கியத்துல சதைர் த தைஹி யுத்தே தகாரம். ஓகே ஓகே. न्यूनैरपि சதைர்யுத்தே. न्यूनैरपि सतैर्युद्धे. न्यूनैरपि सतैर्युद्धे. कोला विध्वंसिभिर्जितः. कोला विध्वंसिभिर्जितः. कोला विध्वंसिभिर्जितः. तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः. तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः. तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः. न्यूनैरपि सतैर्युद्धे कोला विध्वंसिभिर्जितः. न्यूनैरपि सतैर्युद्धे. कोलाविध्वंसिभिर्जितः न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः। तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः। तस्य तैरभवद्युद्धमधिप्रबलदण्डिनः। तस्य तैरभवद्युद्धमधिप्रबलदण्डिनः। न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः। न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः। न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः। முழுக்க சொல்றேன். தஸ்ய தைரபவத்யுத்தமதிப்பிரபலதண்டினः न्यूनैरपि சதைர்யுத்தே கோலாவித்வம்சிபிர்ஜிதः. तस्य तैरभवद्युद्धमधिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः। तस्य तैरभवद्युद्धमधिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः। இந்த ஸ்லோகங்கள் நான் வரிசையா சொல்லிடுறேன். ஓம் நமச்சண்டிகாயி. ஓம் I'm Markandeya உவாச்ச சாவர்ணிः சூரியதனயோ யோ மனுः கத்யதேஷ்டமः நிஷாமய ததுத்பத்திம் விஸ்தராத்கததோ மம மகாமாயானுபாவேன யதா மன்வந்தராதிபः स बभूव महाभागस्तावर्णिस्तनयोरवेः स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रानिवौरसान् बभूवुः भूपाः कोला विध्वंसिनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। वागीशाद्याः सुमनसः सर्व।